तदन्त स्त्रीलिंग प्रकरणे इदन्त शब्दाः आकारान्त शब्दानां प्रक्रिया दृष्टा इदन्तेषु प्रथमः मति शब्दः इकारान्तः स्त्रीलिंगः मति शब्दः मति शब्दः प्रायेण हरिवत् च आधिक्येन सर्वाणि रूपाणि हरि शब्द सदृशानि भवन्ति स्त्रीत्वात् नात्वा अभावः नत्वा अभावः द्वितीयाभक्तौ बहुवचने हरिं हरि हरीन् इति नत्वं कृतं तस्माच्छसो नः पुंसि इत्यनेन तत्र पुंसि इति वर्तते पुंसि एव नत्वं भवति अतः स्त्रियां नत्वं नास्ति तस्मात् द्वितीया बहुवचने मतीः इत्येव रूपं मतीन् इति नत्वं न भवति एवं तृतीयैकवचने हरिणा इति रूपं साधितं तत्र आङः न इत्यादेशो भवति तत्रापि अस्त्रियाम् इति वर्तते आङो नास्त्रियाम् इति सूत्रम् एवञ्च स्त्रियां नात्वम् अपि न भवति अतः नात्वं न इत्युक्तं मत्या अन्यानि रूपाणि हरिशब्दवत् भवन्ति किन्तु अन्योपि कश्चन विशेषः वर्तते मतिशब्दस्य अग्रिमं सूत्रं ङिति ह्रस्वश्च अनेन सूत्रेण नदीसंज्ञा विकल्प्यते तत्र पूर्वं यूस्त्रियाख्यो नदी इति नदीसंज्ञाविधायकं सूत्रं पठितम् ईकारान्तः ऊकारान्तः च शब्दः नित्यस्त्रीलिङ्गः नदीसंज्ञां प्राप्नोति इत्युक्तम् अनेन सूत्रेण ह्रस्वेकारान्तस्य ह्रस्वोकारान्तस्य अपि विकल्पेन नदीसंज्ञा विधीयते सूत्रस्य वृत्तिः वर्तते इयङवङ् स्थानौ स्त्रीशब्दभिन्नौ नित्यस्त्रीलिङ्गौ ईदूतौ एतावत्पर्यन्तम् एकः विभागः ह्रस्वौ च इवर्णो वर्णौ इति द्वितीयः अंशः स्त्रियां वा नदीसंज्ञौ स्तः स्त्रीलिङ्गे विकल्पेन नदीसंज्ञां प्राप्नुतः स्तः ङिति परे ङित् प्रत्यये परे ङे ङसि ङस् इत्येवं ङित् प्रत्ययेषु परेषु विकल्पेन नदीसंज्ञा कस्य नदीसंज्ञा विकल्पेन प्रथमः भागः अस्ति इयङुवङ् स्थानौ स्त्रीशब्दभिन्नौ नित्यस्त्रीलिङ्गौ ईदूतौ तत्र केषाञ्चित् शब्दानाम् इयङ् उवङ् च भवतः पूर्वं पुल्लिङ्गेऽपि अस्माभिः दृष्टम् अजिष्णु धातु भ्रुवां युवोरियङ्वङौ इति सूत्रेण इयङ् उवङ् च विधीयते स्त्रीलिङ्गेऽपि केषाञ्चित् इयङ् उवङ् च भवति यदि इयङ् अथवा उवङ् भवति तर्हि नदीसंज्ञा नास्ति इति निषेधो वर्तते तस्य अपवादः ङिति परे विकल्पेन नदीसंज्ञा वर्तते इति अतः किमुच्यते इयङ् उवङ् स्थानौ च यस्य इयङ् अथवा उवङ् भवितुमर्हति स्त्रीशब्दभिन्नौ स्त्रीशब्दं विहाय स्त्रीः स्त्रियौ स्त्रीशब्दस्यापि इयङ् वर्तते किन्तु तं शब्दं विहाय स्त्रीशब्दभिन्नौ नित्यस्त्रीलिङ्गौ नित्यं स्त्रीलिङ्गे विद्यमानौ ईकारान्त ऊकारान्तौ ङिति विकल्पेन नदीसंज्ञां प्राप्नुतः इति एकः विषयः अयं भागः दीर्घ ईकारान्तस्य दीर्घ ऊकारान्तस्य विषये ईकारान्तशब्दः ऊकारान्तः यः शब्दः यस्य इयङ् उवङ् च भवितुमर्हति नित्यस्त्रीलिङ्गे च वर्तते तादृशः शब्दः ङित् प्रत्यये परे विकल्पेन नदीसंज्ञां प्राप्नोति द्वितीयः भागः अस्ति अत्र
ह्रस्वौ च युवर्णो वर्णौ ह्रस्वेकारान्तः ह्रस्वोकारान्तः शब्दः तस्य नदी संज्ञा एव न प्राप्ता अनेन एव सूत्रेण विकल्पेन नदी संज्ञा विधीयते ङित् प्रत्यये परे अतः ह्रस्वौ च युवर्णौ वर्णौ स्त्रियां वा नदी संज्ञौ स्तः ङिति परे एवञ्च अंशद्वयमस्ति एतस्य इयङ् वङ् स्थानौ इति यदुक्तं तस्य उदाहरणम् अग्रे प्राप्यते इदानीं तु वयम् इदन्तप्रकरणे स्मः ह्रस्वेकारान्तशब्दस्य प्रक्रियां पश्यन्तः स्मः ततः परम् ईकारान्तशब्दानां प्रक्रिया भवति तदा अस्य उदाहरणं लभ्यते इयङ् वङ् स्थानौ ईदूतौ इति उक्तम् उदाहरणं तत्र प्राप्यते इदानीं तु ह्रस्वः ह्रस्वे वर्णान्तः शब्दः वर्तते मदिशब्दः अस्य विकल्पेन नदीसंज्ञा भवति ङित् प्रत्यये परतः यदि नदीसंज्ञा वर्तते तर्हि तत्र सूत्रद्वयं वर्तते एकं तु सद्यः इदमेकं स्वीकुर्मः अग्रयन्यत् सूत्रम् अस्ति आण्नद्याः इति प्रधानं सूत्रं नदीसंज्ञकाभ्यां तत्र आड नदीसंज्ञकात् आडागमः भवति ङित् प्रत्ययस्य आडागमः भवति चेत् उदाहरणार्थं तत्रैव मतिशब्दः ङे इति प्रत्ययः तत्र आडागमः भवति आ ए मकारसेत्संज्ञा आडागमः वर्तते चेत् आटश्च इति सूत्रेण वृद्धिः आटः अचिपरे वृद्धिः एकादेशः भवति अतः उभयोः स्थाने ऐ इत्यादेशः मति ऐ यण्सन्धिः मत्यै अस्तु नदीसंज्ञा नास्ति चेत् हरिशब्दवत् रूपाणि हरये तद्वदेव अत्र मतये एवं मत्याः नदीसंज्ञापक्षे आडागमः वृद्धिः अस्थिति प्रत्ययः अस्ति वृद्धिश्चेत् आस् इति भवति मति आस् मत्यास् मत्याः नदीसंज्ञा नास्ति चेत् तदा हरिशब्दवत् हरेः मतेः एवं षष्ठ्याम् अपि मत्याः मतेः सप्तम्येकवचने मति ङि इति स्थिते तत्र नदीत्वपक्षे औत् इति ङेः औत्वे प्राप्ते ङेः स्थाने औ इति आदेशे प्राप्ते अग्रिमं सूत्रम् इदुद्भ्याम् नदीसंज्ञकाभ्याम् इदुद्भ्याम् परस्य ङेः आम् स्यात् इत् उत् ह्रस्व इकारः ह्रस्वोकारः नदीसंज्ञा भवेत् नदीसंज्ञकाभ्याम् इदुद्भ्याम् परस्य ङेः ङि इति प्रत्ययस्य आम् इति आदेशो भवति अतः आमि कृते आडागमः अपि वर्तते अतः मति ङि इति प्रत्ययः तस्य स्थाने आम् इत्यादेशः आण्नद्याः इति आडागमोऽपि भवति आटश्च इति वृद्धिः पुनः आमित्येव च मति आम् यण्सन्धिः मत्याम् अस्तु एवञ्च नदीसंज्ञकाभ्यां विदुद्भ्यां परस्य ङेः आं स्यात् पक्षे अच्चखेः नदीसंज्ञा अभावपक्षे
हरौ इति रूपं वर्तते तद्वदेव मतौ अच्चकेः इत्यनेन औवित्यादेशः इकारस्य स्थाने अकारः इति रूपद्वयं मत्यां मतौ अस्तु एवञ्च मतिशब्दस्य आधिक्येन हरिशब्दवदेव रूपाणि भवन्ति द्वितीया बहुवचने नकारः नास्ति मतीः तृतीयैकवचने ना इत्यादेशो नास्ति मत्या इत्येव ततः विकल्पेन ङित् प्रत्यये पदे नदीसंज्ञा वर्तते नदीसंज्ञा सत्त्वे आण्नद्याः इत्याडागमः सप्तम्येकवचने ङेः आम् आदेशः च भवतः इति विशेषः तत्र पक्षे हरिशब्दवदेव रूपाणि एवं श्रुत्यादयः एवं सर्वेपि इकारान्तशब्दाः श्रुतिः गतिः इत्यादयः एवमेव रूपाणि प्राप्नुवन्ति अस्तु नास्ति वा अग्रिमः त्रिशब्दः स्त्रीलिङ्गे त्रिशब्दस्य स्थाने स्त्रियाम् आदेशः वर्तते तत्सम्बद्धं सूत्रम् अग्रिममस्ति त्रिचतुरोः स्त्रियां तिसृ च तसृ च त्रिशब्दस्य तिसृ इति आदेशः भवति चतुर् इत्यस्य चतसृ इति आदेशः भवति स्त्रियां वृत्तिः स्त्रीलिङ्गयोः एतयोः अर्थात् त्रिचतुरोः एतौ आदेशौ स्तः तिसृ चतसृ एतौ आदेशौ स्तः विभक्तौ परतः विभक्तिः इति प्रत्ययानां संज्ञा सुप्रत्ययः तिङ्प्रत्ययाश्च विभक्तिः इति व्यवह्रियन्ते विभक्तौ परतः तिसृ चतसृ एतौ आदेशौ भवतः अस्तु पञ्च त्रिशब्दः वर्तते त्रि नित्यं बहुवचनान्तः अतः जस् प्रत्ययः विभक्तौ परतः त्रिशब्दस्य स्थाने तिसृ इत्यादेशः इदानीं गुणः प्राप्तः इदानीं ऋकारान्तः यद्यपि इकारान्तः तिस्रादेशे कृते ऋकारान्तः सम्पन्नः अतः माता मातरौ इत्यत्र मातरः तत्र यथा गुणः भवति एवमत्रापि ऋतोङि सर्वनामस्थानयोः इत्यनेन गुणः प्राप्तः गुणे प्राप्ते अपवादसूत्रं वर्तते अग्रिमम् अचि र ऋतः तिसृ चतसृ एतयोः ऋकारस्य रेफादेशः स्यात् अचि एवञ्च रेफादेशः विधीयते ऋकारस्य स्थाने अचि परे अत्र अस् प्रत्ययः वर्तते एवञ्च अकारः च तस्मिन् पदे ऋकारस्य रेफादेशः भवति अतः रेफादेशे कृते ति स ऋ अस् तिस्रः इति रूपम् इदम् अचिररतः इति सूत्रं गुणदीर्घ उत्त्वानाम् अपवादः गुणः कुत्र प्राप्तः सर्वनामस्थानप्रत्यये परे
एवं सप्तम्येक वचने ऋतो ङी सर्वनामस्थानयोः इति सूत्रम्। मातरौ मातरः मातरं मातरौ मातरी सर्वत्र गुणः भवति ऋकारान्तस्य। एवम् अत्रापि गुणः प्राप्तः गुणं बाधित्वा अचिररतः इत्यनेन रेफादेशः भवति। एवं दीर्घस्य अपवादः पूर्वसवर्णदीर्घः जस्प्रत्यये परे पूर्वसवर्णदीर्घे प्राप्ते पूर्वसवर्णदीर्घं बाधित्वा अचिररतः इत्यनेन रेफादेशः एव भवति। एवम् उत्वस्य ऋत उत् इति उत्वस्यापि अपवादः तत्रापि अचिररतः इत्येव प्रवर्तते। अतः गुण दीर्घ उत्वानाम् अपवादः। अस्तु, तिस्रः द्वितीयविभक्तौ अपि तिस्रः इत्येव पूर्वसवर्णदीर्घं बाधित्वा अनेन रेफादेशः। तिसृभिः तिसृभ्यः तिसृभ्यः आमि षष्ठी बहुवचने तिसृ आम् इति स्थिते अत्रापि रेफादेशे प्राप्ते पूर्वमेकं वार्तिकं पठितमासीत् नुम चीर त्रिद्वद्भावेभ्यः नुट पूर्वविप्रतिषेधेन इति। तत्र अचीर इत्यस्ति नुम चीर इति वर्तते वार्तिके। अचीर इत्यनेन अचीररतः इति इदं सूत्रं गृह्यते। अतः अचीररतः इति रेफादेशं बाधित्वा नुटेव भवति इति वार्तिकस्य अर्थः। तत्र नुमं बाधित्वा अचिररतः इति रेफादेशं बाधित्वा नुम् अचिर त्रिद्वद्भावः त्रिद्वद्भावञ्च बाधित्वा षष्ठी बहुवचने नुडेव भवति इति वार्तिकस्य अर्थः। अतः अत्र रेफादेशं बाधित्वा नुट् भवति नुटि कृते तिसृ नाम। इदानीं दीर्घः प्राप्तः नामि इत्यनेन अजन्तस्य दीर्घः विधीयते। दीर्घे प्राप्ते अग्रिमं सूत्रं न तिसृ चतसृ तिसृ चतसृ एतयोः नामि दीर्घो न स्यात्। अनयोः शब्दयोः नामि परे दीर्घः न भवति। अतः दीर्घ्या दीर्घे अकृते तिसृ नाम नत्वं तिसृणाम् इति रूपम्। अस्तु, तिसृषु सप्तमी बहुवचने अग्रे अत्र पूर्वं त्रिचतुरोः नुट् नुम् मध्ये कः भेदः ह्रस्वनद्यापो नुट् इत्यनेन नुट् विधीयते। नुट् षष्ठी बहुवचने एव भवति आम् प्रत्ययस्य नुडागमः भवति। नुम् प्रायेण आधिक्येन नपुंसकलिङ्गे भवति। कः अचिविभक्तौ इति सूत्रम् अग्रे अजन्तनपुंसकलिङ्गे पठ्यते। तत्र नुमागमः उदाहरणार्थं वारिणी इत्यत्र एकः नकारः अस्ति, सः नुमागमस्य नकारः। अजन्तनपुंसकलिङ्गे अजादौ प्रत्यये परतः नुमागमः विधीयते। नुमागमः अजादौ प्रत्यये परे भवति, नुडागमः आम् प्रत्ययस्य एव। अस्तु,
अश्वः अनश्वः नुमागमः एव खलु। तत्र अत्र यत् नुट इति उच्यते इदानीं यत् वार्तिकं पठितं नुमचरद्रद्वद्भावेभ्यो नुट इति, अत्र नुम् अथवा नुट् इति पदेन तस्य ग्रहणं न भवति। तत् अत्र तु नुम् नुट् इति पदेन अत्र विभक्तो परतः, यानि ये यः नुमागमः विहितः नुटागमः विहितः तस्यैव ग्रहणम्। किमस्ति न लोपो नयः अन्यदेकं सूत्रम् तस्मा नुडचि, तत्रापि नुडागमः एव, किन्तु सः नुडागमः अत्र वार्तिकेन सह नुट् न स्वीकृतः, नुमचरद्भावेभ्यो नुट् इत्यनेन, अत्र नुट् इत्यनेन आमि आमः यः नुट् भवति तस्यैव ग्रहणम्। अनश्वः अत्र नञ् अस्ति, सत्यं नञ् अस्ति, पुनः सोप् तत्रापि एकः नुट् अस्ति, किन्तु सः नुट् अन्यः। अस्तु, इदानीं त्रिचतुरोः स्त्रियां तिस्रिशतस्रौ इत्युक्तं, पञ्च त्रिशब्दः अथवा चतुर्शब्दः स्त्रीलिङ्गे भवेत् तदा एव तिस्र अथवा चतस्र इति आदेशः भवति। इदानीं तदेव स्वीकृत्य अग्रे वदन्ति, स्त्रियाम् इति त्रिचतुरोः विशेषणात् न इह इह तिस्र आदेशः न भवति। कुत्र? प्रियाः त्रयः यस्याः अथवा त्रीणि प्रियाणि त्रीणि यस्याः सा प्रियत्रिः, प्रियत्रि शब्दः अत्र इदं बहुव्रीहिः समासः वर्तते, एवञ्च समस्तं पदं स्त्रीलिङ्गे अस्ति, किन्तु त्रिशब्दः स्त्रीलिङ्गे नास्ति, पुल्लिङ्गे अथवा नपुंसकलिङ्गे, त्रयः त्रीणि वा इति विग्रहवाक्यं प्रदर्शितम्। एवञ्च त्रिशब्दः पुल्लिङ्गे अथवा नपुंसकलिङ्गे वर्तते, स्त्रीलिङ्गे नास्ति, समस्तं पदमेव स्त्रीलिङ्गे वर्तते। किन्तु सूत्रं किं वदति? स्त्रियामिति त्रिचतुरोः विशेषणम् इति उक्तम्, अर्थात् स्त्रीलिङ्गे त्रिशब्दः भवेत् तदा एव तिस्रादेशः भवति। अत्र स्त्रीलिङ्गे त्रिशब्दो नास्ति, समस्तं पदमेव स्त्रीलिङ्गे वर्तते, अतः तिस्रादेशो न भवति, तस्मात् प्रियत्रिः इत्येव रूपम्। मतिशब्दवत् रूपाणि, एवञ्च इकारान्तस्त्रीलिङ्गप्रियत्रिशब्दः मतिशब्दवत् रूपाणि प्राप्नोति। आमितु प्रियत्रयाणामिति विशेषः, मतिशब्दापेक्षया कश्चन विशेषो वर्तते, कः? त्रयस्त्रयः इति सूत्रम् उक्तमस्ति पूर्वं, तेन सूत्रेण त्रयादेशः भवति चेत् प्रियत्रयाणामिति षष्ठी बहुवचने रूपं भवति। अन्यत्र सर्वत्रापि मतिशब्दवदेव रूपाणि। अग्रे प्रियाः तिस्रः यस्य सः इति विग्रहे, अत्र किम् अस्ति? त्रिशब्दः स्त्रियां वर्तते, समस्तं पदं पुल्लिङ्गे अस्ति। प्रियाः तिस्रः यस्य सः, इदानीं किं भवति इति प्रश्नः। इति विग्रहे तु तिस्रादेशः भवत्येव, अतः प्रियतिस्रशब्दः, प्रियाः तिस्रः इति विग्रहे तिस्रादेशः भवति, एवञ्च प्रियतिस्र इति शब्दः सिद्ध्यति, अतः प्रियतिस्रशब्दश्चेत् तदा प्रियतिसा
मातृशब्दः चेत् माता ऋकारान्तः मातृशब्दः माता इति रूपं भवति एवं ऋकारान्तः प्रियतिसृशब्दः प्रियतिसा इति रूपं प्रक्रिया समाना एतेषां प्रयोगः वाक्ये कथं स्यात् इति प्रश्नः कृतः इदं तु बहुव्रीहिसमासः इति कारणात् विशेषणं भवति सः प्रियति सा कस्यचन विशेषणम् अथवा नाम अपि वक्तुं शक्यते हरीशः प्रियति सा कः अर्थः प्रियाः तिस्रः यस्य सः प्रियति सा भवति एवञ्च विशेषणपदं यथा पीताम्बरः विष्णुः इति उच्यते पीतम् अम्बरं यस्य सः पीताम्बरः विष्णुः एवं प्रियाः तिस्रः यस्य सः प्रियति सा हरीशः इति किमपि विशेषं योजनीयं तावदेव अस्तु ततः प्रियतिस्रौ प्रियतिस्रः अत्र सर्वत्रापि अचिररुतः इत्यनेन रेफादेशः भवति अतः प्रियतिस्रौ रेफादेशः माता मातरौ मातरः तत्र गुणः कृतः किन्तु रेफः गुणदीर्घ उत्त्वानाम् अपवादः इत्युक्तम् अतः गुणं बाधित्वा अतिररतः इत्यनेन रेफादेशे कृते प्रियतिस्रौ इत्येव रूपम् एवं प्रियतिस्रः प्रियतिस्रम् इत्यादि सर्वत्र अजादौ प्रत्यये पदे अतिररतः इत्यनेन रेफादेशो भवति अग्रे पुल्लिङ्गस्य स्त्रीलिङ्गस्य स्त्रीलिङ्ग समस्तं पदं स्त्रीलिङ्गे चेत् किम् इत्युक्तं समस्तं पदं पुल्लिङ्गे चेत् उदाहरणं दत्तं तेन समस्तं पदं नपुंसकलिङ्गे चेत् किम् इति उदाहरणं दीयते प्रियाः तिस्रः यस्य तत् कुलं प्रियत्रि अत्र त्रिशब्दः स्त्रीलिङ्गे वर्तते विग्रहवाक्ये किन्तु समस्तं पदं नपुंसकलिङ्गे अस्ति किन्तु अस्मिन् उदाहरणे तिस्रादेशः न भवति किमर्थं न भवति वृत्तिः का आसीत् विभक्तौ परतः इत्यासीत् त्रिचतुरोः तिसृचतस्र एतौ आदेशौ भवतः विभक्तौ परतः अतः प्रक्रियावस्थः कथमस्ति प्रियशब्दः प्रियाः तिस्रः इति खलु च प्रिया प्रियाः इति बहुवचनम् अतः जस् प्रत्ययः तिस्रः इत्यपि बहुवचनं त्रि जस् एवमस्ति इदानीं तिस्रादेशः आदौ कर्तुं न शक्यते किमर्थम् इति चेत् अत्र सुपोथात् प्रातिपदिकयोः इति सूत्रमस्ति तेन सूत्रेण प्रत्ययस्य लुक् भवति प्रियत्रि इति प्राप्तम् लुक् चेत् अङ्गकार्यं न भवति इति पूर्वं पठितमस्ति न लुमता अङ्गस्य लुमता शब्देन लुप्ते तन्निमित्तकम् अङ्गकार्यं नास्ति अतः प्रियत्रि इति अवशिष्टम् इदानीं किं क्रियते पुनः सुप्रत्ययः सुप्रत्यये कृते इदानीं तिस्रादेशः भवतु इति प्रश्ने सुप्रत्ययस्यापि लुक् भवति नपुंसकलिङ्गे स्वमोर्नपुंसकात् इति सूत्रम् अग्रे पठामः नपुंसकलिङ्गप्रकरणे तेन अस्यापि प्रत्ययस्य लुक् अतः तिस्रादेशः भवितुम् अर्हति सुप्रत्यये परतः एवञ्च प्रियत्रि इत्येव रूपम् अवशिष्यते एवञ्च प्रियाः तिस्रः विग्रहवाक्ये यद्यपि तिस्रः इति प्रदर्शितं तथापि समस्तपदे तिस्रादेशो नास्ति प्रियाः तिस्रः यस्य तत्कुलं प्रियत्रि स्वमोः लुकालुप्तत्वेन प्रत्ययलक्षणाभावात् प्रत्ययलोपे प्रत्ययलक्षणम् इति अत्र न प्रवर्तते किमर्थम् इदं लुक् लुक् चेत् न लुमता अङ्गस्य लुमताशब्देन लुप्ते अङ्गकार्यं नास्ति इति निषेधः वर्तते अतः
न तिस्रादेशः तिस्रादेशः न भवति न लुमता इति निषेधस्य अनित्यत्वात् पक्षे प्रिय तिस्र न लुमता अंगस्य इति निषेधः अनित्यः इति स्वीक्रियते सर्वत्र सह निषेधः नास्ति इति एवञ्च सह निषेधः अनित्यः इति पक्षे तदा प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रं प्रवर्तते यदि तत्सूत्रं प्रवर्तते प्रत्ययः लुप्तः चेदपि प्रत्ययनिमित्तकं कार्यं भवितुमर्हति अतः सुप्रत्यये लुप्ते अपि तन्निमित्तं कार्यम् इति क्रियते तर्हि तिस्रादेशः भवति एवञ्च न लुमता इत्यस्य अनित्यत्वपक्षे प्रियतिस्र इति रूपं सिद्ध्यति नपुंसकलिङ्गे अतः प्रियत्री अथवा न लुमता इत्यस्य अनित्यत्वपक्षे प्रियतिस्र इति रूपम् अर्थः कः एवञ्च अर्थः इदं कुलस्य विशेषणं कृतम् अथवा कुलस्य एव करणीयमिति नास्ति अन्यत् किञ्चित् नपुंसकलिङ्गपदमस्ति चेत् तस्य विशेषणं भवितुमर्हति उदाहरणार्थं मित्रम् इति नपुंसकलिङ्गे विद्यमानं पदम् प्रियाः तिस्रः यस्य तत् मित्रं प्रियत्रि एवञ्च तस्य मित्रस्य तिस्रः प्रियाः वर्तन्ते इत्यर्थः मम मित्रं प्रियत्रि अथवा प्रियतिस्र तिस्रः प्रियाः वर्तन्ते इति अर्थः भवति विशेष्यं नपुंसकलिङ्गे भवेत् तावदेव अस्तु तत्र प्रियाः इत्यनेन किं स्वीकर्तव्यं यत्किञ्चित् तत्र प्रियाः इत्यपि किञ्चित् विशेषणमेव खलु एवञ्च तिस्रः प्रियाः प्रियाः पुत्र्यः इति भवितुमर्हति एवं कः अर्थः इति निश्चेतुं शक्य यं कमपि अर्थं यत् प्रियाः स्त्रीलिङ्गे वर्तते अतः स्त्रीत्वबोधकं किमपि पदम् अपेक्षितं प्रियाः तिस्रः यस्य प्रियाः पुत्र्यः तिस्रः वर्तन्ते तस्य तदा प्रियाः तिस्रः यस्य तत् मित्रं प्रियत्रि किमर्थं तिस्रः प्रियाः पुत्र्यः वर्तन्ते इति अर्थः वक्तुं शक्यते अग्रे प्रियत्रि अथवा प्रियतिस्र एकवचने औ प्रत्यये परे तु तस्य लुक् नास्ति इति कारणेन तिस्रादेशः भवत्येव एवञ्च प्रियतिस्र औ नपुंसकलिङ्गे इदं पदमस्ति तत्र नपुंसकलिङ्गे ज्ञायते प्रक्रिया ईतिशि इत्यादेशो भवति औ प्रत्ययस्य एवञ्च प्रियतिस्र इ इदानीं रत्वम् अचिरतः इत्यनेन रेफादेशः भवति उतः उत नुं भवति नुं तु नपुंसकलिङ्गे विधीयते इति तदानीमुक्तम् इकः अचिविभक्तौ इति सूत्रं वर्तते तेन नुमागमः भवति उत अचिररतः इत्यनेन रेफादेशो भवति इति प्रश्ने रत्वात् पूर्वविप्रतिषेधेन नुम् इति अन्यदेकं वार्तिकं रत्वापेक्षया नुमागमः एव पूर्वविप्रतिषेधेन अर्थात् रत्वं परं नुमागमः अष्टाध्याय्यां पूर्वमस्ति पूर्वमस्ति चेदपि तदेव प्रवर्तते अतः नुमागमे कृते प्रियतिसन् इति भवति प्रियतिसृ नुमागमः न प्रियतिसृ न इ इदानीं रेपो वर्तते ऋकारः अस्ति अतः नत्वं प्रिय तिसृणी इति रूपम् अत्र दत्तमस्ति प्रियतिसृणी प्रियतिसृणि वारि वारिणी वारिणि एवं प्रियतिसृ प्रियतिसृणी प्रियतिसृणि
कथम नपुंसकलिंगे प्रक्रिया इति अग्रे जानीमः अचिन्त्य नपुंसकलिंग प्रकरणे अतः सद्यः चिन्ता मास्तु। तृतीयादिषु नपुंसकलिंगे तृतीया विभक्तितः आरभ्य कश्चन विशेषः उक्तः अस्ति वक्ष्यमाण पुंवद्भाव विकल्प वक्ष्यमाण इत्यर्थम् उक्तम् अचिन्त्य नपुंसकलिंगे ज्ञायते तद्विषये अतः वक्ष्यमाण पुंवद्भाव विकल्प पुंवद्भावः विहितः अस्ति तत्र विकल्पेन पुंवद्भावः विधीयते तस्मात् पर्यायेण नुम्रभावो तत्र नपुंसकलिंगे इति पुंवद्भावः वर्तते तर्हि अचिरगतः इति सूत्रं प्रवर्तते पुंवद्भावः नास्ति चेत् नुमागमः भवति अतः रूपद्वयं सिद्ध्यति प्रियति तृणा प्रियति स्रा इत्यादि एतद् विषये अग्रे जानीमः नपुंसकलिंगे स्पष्टं भवति अस्तु अतः अग्रे सरामः एवञ्च त्रिशब्दस्य प्रक्रिया उक्ता इदानीम् इकारान्तस्त्रीलिङ्गः द्विशब्दः द्विशब्दस्य त्यदादीनाम् अह इति सूत्रं पाठितम् द्विऔ इति स्थिते त्यदादीनाम् अह विभक्तौ परतः त्यदादयः ये वर्तन्ते त्यदादिः गणः तत्र द्विशब्दोऽपि अस्ति तेषाम् अकारः अन्तादेशः भवति अर्थात् इकारस्य स्थाने अकारादेशः एवञ्च द्विऔ इत्यस्ति अकारादेशे कृते द्व औ इदानीम् अयम् अकारान्तः इत्यतः स्त्रियां टाप् प्रत्ययः भवति अजादि अतः टाप् अजादितः टाप् इत्यनेन टाप् किमर्थं टाप् स्त्रीलिङ्गे वर्तते द्विशब्दः अत्र टाप् इत्यत्र केवलम् आकारः अवशिष्यते अतः द्व आ औ अकस्वर्णे दीर्घः एवञ्च द्वाशब्दः जातः द्विशब्दः किन्तु प्रक्रियायां किं भवति अकारादेशे कृते टापि च कृते द्वा इति जातं द्वा औ इदानीं तु आकारान्तरमाशब्दवत् रमा रमे रमाः एवं द्वा औ इत्यस्ति अत्रापि शि इत्यादेशो भवति अतः द्वे इति रूपं सिद्ध्यति इकारान्तः चेदपि आकारान्तरमाशब्दवदेव रूपाणि प्राप्नोति अतः एव द्वे द्वे रमे रमे द्वाभ्यां रमाभ्यां सर्वत्र आदौ त्रिदादीनाम इत्यनेन अकारः कर्तव्यः ततः टाप् किञ्च आकारान्तसिद्ध्यति ततः आकारान्तशब्दौ प्रक्रिया अनुवर्तनीया द्वाभ्यां द्वाभ्यां द्वयोः द्वयोः अस्तु द्वयोः रमयोः एकारः एत्वं ततः एचोयवायावः अस्तु इति इदन्ताः ह्रस्वेकारान्तशब्दाः समाप्ताः अग्रे अजन्तस्त्रीलिङ्गे ईदन्तप्रकरणम् ईकारान्तशब्दाः अग्रिमः शब्दः वर्तते गौरीशब्दः गौर इति आसीत् स्त्रीलिङ्गे स्त्रीप्रत्ययो भवति अतः गौरी इति रूपं सिद्ध्यति गौरीशब्दात् सुप्रत्ययः गौरी सु हलङ्याभ्यो दीर्घात् सुतिस्य प्रक्तं हल इति सूत्रं पूर्वं पठितमस्ति तेन सूत्रेण सुप्रत्ययस्य लोपः अतः गौरी गौरी गौर्यौ गौर्यः तत्र गौरी औ इति स्थिते पूर्वसवर्णदीर्घः न भवति दीर्घात् जसि च इति सूत्रं पठितमस्ति दीर्घात् जसि इचि च परे पूर्वसवर्णदीर्घः नास्ति अतः गौरी औ पूर्वसवर्णदीर्घाभावे यणि गौर्यौ गौरी अस् पूर्वसवर्णदीर्घो नास्ति यण् गौर्यः सम्बोधने नदीसंज्ञा वर्तते अतः नदीकार्य नदीसंज्ञानिमित्तकानि कार्याणि भवन्ति तत्र आदिमं कार्यमस्ति सम्बुद्धौ ह्रस्वः अम्बार्थनद्योः ह्रस्वः इति सूत्रेण
अतः ह्रस्वे कृते हे गौरी प्रत्ययस्य लोपः भवति। हे गौर्यौ हे गौर्यः, गौरीं गौर्यौ गौरीः, गौर्या गौरीभ्यां गौरीभिः। नित्प्रत्ययेषु परेषु आण्नद्याः इत्यनेन आडागमः वर्तते, अतः गौर्यै गौरीभ्यां गौरीभ्यः गौर्याः आडागमः, गौरीभ्यां गौरीभ्यः, गौर्याः गौर्योः गौरी आम् नदी संज्ञा अस्ति, अतः ह्रस्वनद्यापो नुट इत्यनेन नुडागमः भवति गौरीणां। गौर्यां नदी संज्ञा वर्तते, अतः ङेरां नद्यां नीभ्यः इत्यनेन ङेः आम् आदेशः गौर्यां गौर्योः गौरीषु। एवञ्च सर्वाण्यपि सूत्राणि पूर्वं पाठितानि सन्ति, बहुश्रेयसि इत्यादि शब्दानि पुल्लिङ्गे दृष्टानि, यत्र नदी संज्ञा आसीत् तद्वदेव अत्रापि प्रक्रिया भवति। एवं वाणी नदी नद्यादयः, वाणी शब्दः नदी शब्दः सर्वेपि एवमेव रूपाणि प्राप्नुवन्ति। अग्रे सखी शब्दः, ईकारान्तः स्त्रीलिङ्गः सखी शब्दः, प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति काचित् परिभाषा पूर्वम् अधीता। अतः सखा सखि शब्दः यः ह्रस्वेकारान्तः शब्दः पुल्लिङ्गे दृष्टः, तस्य अनङादेशः भवति इति दृष्टं। सखा सखायौ सखायः अनङ्सौ इति सूत्रं पठितम्। एवं सर्वनामस्थाने परे णिद्वद्भावः उक्तः सख्युरसम्बुद्धौ इति सूत्रेण, तत्सर्वम् अत्रापि प्राप्येत प्रातिपदिकग्रहणे लिङ्गविशिष्टस्य। अयं तु स्त्रीलिङ्गविशिष्टः शब्दः, अतः लिङ्गविशिष्टः सखिशब्दस्य एव स्त्रीप्रत्यये कृते सखीशब्दः भवति। अतः सखिशब्दस्य यानि कार्याणि उक्तानि तानि लिङ्गविशिष्टस्य अपि भवन्ति इति स्वीकारात् सखीशब्दस्य अपि अनगादेशः निद्वद्भावः च प्राप्तः। एवं प्राप्ते, तदेव अत्र उक्तं पङ्क्तिः वर्तते, प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणात्। प्रातिपदिकग्रहणं कुत्र अस्ति? अनङ्सौ सख्युरसम्बुद्धौ इति सूत्रद्वये सखि इति पठितमस्ति। लिङ्गविशिष्टस्यापि ग्रहणम्, सखी शब्दः यः अत्र वर्तते ईकारान्तः स्त्रीप्रत्ययविशिष्टः, तस्यापि ग्रहणं भवति इति ग्रहणात् अनङ् निद्वद्भावे च प्राप्ते। सूत्रद्वयस्यापि प्राप्तौ, अन्यद्वार्तिकं वर्तते विभक्तौ लिङ्गविशिष्ट अग्रहणम्। विभक्तिनिमित्तके कार्ये कर्तव्ये, विभक्तौ इत्यस्य विभक्तिनिमित्तके कार्ये कर्तव्ये लिङ्गविशिष्टस्य ग्रहणं न भवति इत्यर्थः। अनङ्सौ इति सूत्रं सुप्रत्ययम् आश्रित्य आदेशविधायकं सूत्रम्, विभक्तिनिमित्तकं कार्यम्। एवं निद्वद्भावः अपि विभक्तिनिमित्तकं कार्यं, विभक्तिः इत्यनेन प्रत्ययाः गृह्यन्ते। विभक्तौ, अतः विभक्तिनिमित्तके कार्ये कर्तव्ये लिङ्गविशिष्टस्य अग्रहणम् इति नियमेन सखिशब्दस्य यानि कार्याणि उक्तानि तानि सखीशब्दस्य न भवन्ति, अतः अनङपि नास्ति निद्वद्भावोऽपि नास्ति। एवञ्च सखी सख्यौ सख्यः इत्येवं गौरीशब्दवदेव रूपाणि, कोऽपि विशेषः नास्ति इत्यर्थः। अस्तु, सखी सख्यौ इति लिखितमस्ति, सख्यः इत्यादि गौरीवत्। एवञ्च सखीशब्दस्य गौरीशब्दस्य च प्रक्रियायां कोऽपि विशेषः नास्ति। अग्रे लक्ष्मीशब्दः, इकारान्तस्त्रीलिङ्गः लक्ष्मीशब्दः।
लक्ष्मी शब्दः पूर्वमपि उक्तम् अयम् ञन्तः न स्ति प्रत्ययान्तः नास्ति अतः हल्ङ्याभ्यो दीर्घादि तत्र ञन्तात् आबन्तात् सुप्रत्ययस्य लोपः इत्युक्तमस्ति अयम् स्त्री प्रत्ययान्तः एव न गुणादिसूत्रेण सिद्धः शब्दः अयम् लक्षधातोः मुट् ई च ईति प्रत्ययः मुट् इत्यागमः लक्ष्मी इति रूपं सिद्ध्यति स्त्री प्रत्ययः नास्ति अत्र तस्मात् सुप्रत्ययस्य लोपः अपि न भवति अतः लक्ष्मीः इत्येव रूपं प्रथमायाम् एकवचने तदेव उक्तम् अङ्यन्तत्वात् ञ्यन्तः न अयम् इत्यतः न सुलोपः सुप्रत्ययस्य लोपः न भवति लक्ष्मीः शेषं गौरीवत् केवलं प्रथमैकवचने सुप्रत्ययस्य लोपः न भवति अन्यत्र गौरीशब्दवदेव रूपाणि विशेषो नास्ति एवं तरी तन्त्री आदयः तरी तन्त्री इत्यादयः शब्दाः अपि एतादृशाः एव लक्ष्मीशब्दसदृशाः अर्थात् तत्रापि सुप्रत्ययस्य लोपः न भवति ते सर्वेपि गुणादिप्रक्रियया सिद्धाः शब्दाः अग्रिमः शब्दः स्त्रीशब्दः ईकारान्तः स्त्रीलिङ्गः स्त्रीशब्दः अयं स्त्रीप्रत्ययान्तः एव शब्दः अतः सुप्रत्ययस्य लोपः कृतः अस्ति स्त्री यतः स्त्री औ इति स्थिते स्त्री औ इदानीम् अग्रिमं सूत्रं स्त्रीशब्द स्त्रियाः स्त्रीशब्दस्य इयङ् स्यात् अजादौ प्रत्यये परे स्त्रीशब्दः वर्तते अस्य अस्मात् अजादौ प्रत्यये परे औ इति अजादिः प्रत्ययः अतः इयङ् आदेशः भवति एवञ्च इयङ् ङित् अन्त्यस्य स्थाने आदेशः अतः स्त्रीय स्त्रीय औ स्त्रियौ स्त्रियौ स्त्रियः सम्बोधने नदी संज्ञा वर्तते अतः ह्रस्वः हे स्त्री हे स्त्रियौ हे स्त्रियः ततः अमि द्वितीयैकवचने स्त्री अम् अग्रिमं सूत्रं वा अंशसोः अमि शसि च स्त्रियाः इयं वा स्यात् अमि शसि च परतः स्त्रियाः इयङ् आदेशः विकल्पेन भवति एवञ्च इयङ् आदेशे कृते स्त्रियम् इति रूपम् इयङ् आदेशे अकृते अमि पूर्वः इत्यनेन पूर्वरूपं स्त्रीम् इति रूपम् अस्तु स्त्रियं स्त्रीं स्त्रियौ शसि अपि इयङ् विकल्पेन इयङि कृते स्त्रियः इति रूपम् इयङि अकृते प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्णदीर्घः स्त्रीः इति रूपम् स्त्रियं स्त्रीं स्त्रियौ स्त्रियः स्त्रीः इति द्वितीयाभक्तौ रूपाणि अस्तु तृतीयाभक्तिः इतः परं तु इयं सर्वत्र भवति अतः स्त्रिया स्त्रीभ्यां स्त्रीभिः स्त्रियै नदीसंज्ञा अस्ति अतः आडागमः कृतः आटश्च इति वृद्धिः एवञ्च ऐ इति प्रत्ययः इयङि कृते स्त्रियै स्त्रीभ्यां स्त्रीभ्यः स्त्रियाः आडागमः स्त्रीभ्यां स्त्रीभ्यः स्त्रियाः स्त्रियोः अत्रापि इयं स्त्री आं षष्ठी बहुवचने परत्वात् नुट् इयङं बाधित्वा परत्वात् नुडागमः स्त्रीणां सप्तम्येकवचने नदीसंज्ञा अस्ति अतः आम् आदेशः आडागमोऽपि वर्तते स्त्रियां स्त्रियोः स्त्रीषु
इत्येवं रूपाणि। अस्तु अग्रे अत्र इदानीं पुनः समासं प्रदर्शयन्ति। स्त्रियं अतिक्रान्तः अतिस्त्रीः, अतिस्त्रीः स्त्रियम् अतिक्रान्तः इति समासे कृते ह्रस्वो भवति समासे, अतः अतिस्त्री शब्दः ह्रस्वान्तः, अतिस्त्रीः अतिस्त्रियौ इति रूपम्। अत्र किमर्थमिदम् उक्तम् इति चेत् अग्रे कश्चन श्लोकः उक्तः, गुणनाभा वौत्वनुड्भिः परत्वात् पुंसि बाध्यते क्लीबे नुमा च स्त्री शब्दस्य इयङित्यवधार्यताम्। गुण नाभाव औत्व नुड्भिः परत्वात् पुंसि बाध्यते, कः बाध्यते इयङ्, क्लीबे क्लीबे नपुंसकलिङ्गे, नुमा च स्त्री शब्दस्य इयङ् बाध्यते इति अवधार्यताम् इति ज्ञायताम्। एवञ्च पुल्लिङ्गे पुंसि बाध्यते इति प्रथमा पङ्क्तिः, पुल्लिङ्गे गुण गुणेन गुणः नाभावः, नाभावः हरिणा इत्यत्र ना आङ्गो ना इति नाभाव औत्व नुड्भिः एतैः इयङ् बाध्यते, अर्थात् इयङं बाधित्वा एते एव भवन्ति इत्यर्थः, इयङ् न भवति, गुणनाभाव औत्व नुटः एव पुल्लिङ्गे भवन्ति। क्लीबे इयङं बाधित्वा नुमागमः एव भवति इति श्लोकस्य अर्थः। उदाहरणम् अग्रे यच्छन्ति, अतिस्त्रीः अतिस्त्रियौ अतिस्त्रयः, अतिस्त्री असौ इति स्थिते, हरिः हरि हरयः तथा रूपाणि। अत्र अतिस्त्रयः इत्यत्र जसि च इत्यनेन गुणः प्राप्तः, पुनः स्त्रीशब्दस्य इयङपि प्राप्यते, अत्र परत्वात् गुणः एव भवति। किञ्च इदं गुणस्य उदाहरणं, गुण नाभाव उत्तनुर्भिः गुणस्य उदाहरणम् अतिस्त्रयः। अग्रे सम्बोधने हे अतिस्त्रे हे हरे, अतिस्त्रियौ हे अतिस्त्रियौ हे अतिस्त्रियः, वांशसोः अत्र तु विकल्पेन इयङ् अस्ति एव, अतिस्त्रियम् अतिस्त्रिम् अतिस्त्रियौ अतिस्त्रियः अतिस्त्रीन् द्वितीयभक्तौ तु इयङ् भवत्येव विकल्पेन। नाभावस्य उदाहरणम् अतिस्त्रिणा हरिणा, अत्र इयङं बाधित्वा नाभावः एव भवति अतिस्त्रिणा। अग्रे अतिस्त्रिणा अतिस्त्रिभ्याम् अतिस्त्रिभ्यः, तृतीया खलु अतिस्त्रिभिः, चतुर्थी हरये, तत्र गुणः कृतः अस्ति घेरङ् इति इत्यनेन, एवमत्रापि भवत्येव अतिस्त्रये, हरिशब्दवदेव रूपाणि सन्ति। अग्रे पञ्चम्येकवचने गुणः पुनः अङ्गसिंहसंश्च इति पूर्वरूपं हरेः इति रूपं कृतम्, एवम् अतिस्त्रेः, षष्ठी अपि अतिस्त्रेः अतिस्त्रियोः, षष्ठी बहुवचने अतिस्त्रीणाम्। सप्तमी अतिस्त्रौ, इदम् औत्वस्य उदाहरणं, नुडागमः षष्ठी बहुवचने अतिस्त्रीणाम् इति नुट, सप्तम्येकवचने औत्वम्, गुण नाभाव औत्व नुड्भिः इयङ् बाध्यते पुल्लिङ्गे, इयङं बाधित्वा एते एव प्रवर्तन्ते इति अर्थः। अतिस्त्रौ अतिस्त्रियोः अतिस्त्रिषु इति रूपाणि, अर्थात् हरिशब्दवद् रूपाणि भवन्ति। अग्रे इतोपि एका कारिका वर्तते, ओस्यौकारे च नित्यं स्यात् अंशसोऽस्तु विभाषया इयादेशोचिनान्यत्र स्त्रियाः पुंसि उपसर्जने। पूर्वं किमुक्तम्, इयङ् कुत्र न भवति इत्युक्तं, केन इयङ् बाध्यते इत्युक्तम्, अनया कारिकया इयङ् कुत्र भवति इति उच्यते। ओसि औकारे च नित्यं स्यात्,
ओसि ओसिति षष्ठी द्विवचन प्रत्ययः एवं सप्तमी द्विवचन प्रत्ययः ओसि औकारे सू औ खलु अतिस्त्री अतिस्त्रियौ इति कृतमस्ति च औकारे परे प्रथम द्विवचने द्वितीय द्विवचने ओसि औकारे च नित्यं स्यात् तत्र नित्यं इयं भवति अंशसोस्तु विभाषय अमीशसि च इयं विकल्पेन वांशसोः सूत्रं वर्तते अतः अंशसोस्तु विभाषय इयादेशः अचि अचि परे अजादौ प्रत्यये परे अत्र एव इयङादेशः न अन्यत्र अन्यत्र इयादेशः न भवति स्त्रियाः पुंसि उपसर्जने स्त्रीशब्दः यदा पुंसि प्रयुज्यते उपसर्जनत्वेन उपसर्जनं पूर्वमपि उक्तं तत्र अन्यपदार्थस्य प्राधान्यं भवति तत्र स्त्रीशब्दः गौणः भवति चेत् उपसर्जनम् इति उच्यते अत्र स्त्रियम् अतिक्रान्तः इति विशेष्यं पुल्लिङ्गे वर्तते अतः स्त्रीशब्दः अत्र उपसर्जनं भवति एवञ्च स्त्रियाः पुंसि उपसर्जने अत्रैव इयङादेशः अन्यत्र इयङादेशो नास्ति इति श्लोकस्य अर्थः अस्तु ततः परं नपुंसकलिङ्गे उदाहरणं प्रदर्श्यते क्लीबे तु नुम् च स्त्रियम् अतिक्रान्तम् इति विग्रहवाक्यं दर्शनीयम् अतिस्त्री अतिस्त्रिणी इयङं वाचित्वा नुमागमः भवति इत्यर्थः अति क्लीबे नुमा च इति आसीत् पूर्वस्मिन् श्लोके क्लीबे नुमा च स्त्रीशब्दस्य इयङं वाचित्वा नुमागमः भवति अतः नुमागमे कृते अतिस्त्री अतिस्त्रिणी अतिस्त्रीणि अतिस्त्रिणा अतिस्त्रिणे इत्यादि ङे प्रभृतौ अजादौ वक्ष्यमाणपुंवद्भावात् पक्षे प्राग्वत् रूपं पक्षे पुंवद्भावः अपि अर्थः वर्तते पुंवद्भावः वर्तते चेत् हरिष्पदवत् रूपाणि भवन्ति तत् पुंवद्भावः नाम कः किं भवति अत्र इति तत्र नपुंसकलिङ्गे ज्ञायते अतः चिन्ता मास्तु किन्तु पुंवद्भावः अस्ति चेत् पक्षे पुंवदपि रूपाणि भवन्ति इत्येव एवञ्च अतिस्त्रये अतिस्त्रिणे अतिस्त्रेः अतिस्त्रिणः पुंवद्भावपक्षे तत्र पुंवद्रूपाणि प्रदर्श्यमानानि सन्ति अतिस्त्रेः इति पुंवद्भावपक्षे पक्षे नपुंसकलिङ्गः इति कारणे नुमागमः एवञ्च अग्रे अजन्तनपुंसकलिङ्गे इदं स्पष्टं भवति अतिस्त्रेः अतिस्त्रिणः अतिस्त्रियोः अतिस्त्रिणोः पुंवद्भावस्य पुनः नुमागमस्य रूपद्वयं प्रदर्श्यते स्त्रियां तु प्रायेण पुंवत् अर्थात् स्त्रियम् अतिक्रान्ता इति विग्रहे स्त्रियम् अतिक्रान्तः इति विग्रहः चेत् किम् इत्युक्तं स्त्रियम् अतिक्रान्तम् इति विग्रहश्चेत् किम् इत्युक्तं स्त्रियम् अतिक्रान्ता इति विग्रहे किम् इति उच्यते स्त्रियां तु अर्थात् विशेष्यं स्त्रीलिङ्गे वर्तते चेत् प्रायेण पुंवत् प्रायेण पुंवदेव रूपाणि तर्हि कुत्र प्रायेण किमर्थम् उक्तम् इति चेत् शसि द्वितीया बहुवचने तत्र नकारः न भवति हरीन् इति रूपम् एवम् अत्र अतिस्त्रीः अतिस्त्रीन् इति रूपं नास्ति एवम् अतिस्त्रिया इत्येव नाभावः अपि नास्ति अतिस्त्रिणा इति रूपं कृतम् अत्र नाभावः नास्ति अतिस्त्रिया किमर्थम् आङ्गः न अस्त्रियाम् इति वर्तते अस्ति स्त्रियां नाभावः नास्ति गिति ह्रस्वश्च इति ह्रस्वान्तत्वप्रयुक्तः विकल्पः अत्र पूर्वं गिति ह्रस्वश्च इति सूत्रं पठितं गिति ह्रस्वश्च इत्यनेन ह्रस्वान्तः शब्दश्चेत् विकल्पेन नदी संज्ञा इति उक्तम्
तथा अस्यापि विकल्पेन नदी संज्ञा वर्तते। किमर्थम अतिस्त्री इति ह्रस्वान्तः शब्दः अतः विकल्पेन नदी संज्ञा वर्तते तस्मात् रूपद्वयं सिद्ध्यति इति उक्तम्। इति ह्रस्वश्च इति ह्रस्वान्तत्व प्रयुक्तः विकल्पः। अस्त्री इति तत्र कश्चन प्रश्नः इति ह्रस्वश्च इत्यत्र स्त्री शब्दस्य न इति वर्तते यदि वृत्तिं पश्यन्ति यङ् वङ् स्थानौ स्त्री शब्द भिन्नौ इत्यस्ति। स्त्री शब्दस्य नदी संज्ञा विकल्पेन नास्ति इति उक्तम्। एवञ्च अयं स्त्री शब्दः एव अतः कथम् अत्र विकल्पः इति चेत् तत्र स्त्री शब्दस्य दीर्घान्तस्य विषये एव निषेधः कृतः। अयं तु ह्रस्वान्तः स्त्री शब्दः अतिस्त्री शब्दः अतः ह्रस्वान्तस्य विषये निषेधो नास्ति तस्मात् विकल्पेन नदी संज्ञा अस्ति एव। तदेव उच्यते अत्र अस्त्रि इति तु इयङ् वङ् स्थानौ इत्यस्यैव पर्युदासः। इयङ् वङ् स्थानौ इति यदुक्तं पूर्वम् इयङ् वङ् स्थानौ स्त्री शब्दभिन्नौ इत्यस्ति वृत्तौ। इयङ् वङ् यस्य भवति कस्य स्त्री शब्दस्य विहितः दीर्घान्तस्त्री शब्दस्य विधीयते तत्तस्य पर्युदासः तद्विषये नदी संज्ञा नास्ति इत्येव निषेधः। इयङ् वङ् स्थानौ इत्यस्यैव पर्युदासः तत्सम्बद्धस्यैव अनुवृत्तेः किञ्च दीर्घस्य अयं निषेधः न तु ह्रस्वस्य। दीर्घस्त्री शब्दस्य विषये एव निषेधः अयं तु ह्रस्वान्तः वर्तते अतः ङिति ह्रस्वश्च इत्यत्र यः निषेधः पठितः सः ह्रस्वान्तशब्दस्य विषयेण तत्र तु विकल्पेन नदीसंज्ञा अस्ति एव। किञ्च नदीसंज्ञा वर्तते चेत् आडागमः भवति अतिस्त्रियै नदीत्वाभावे अतिस्त्रये एवम् अतिस्त्रियाः अतिस्त्रेः पक्षे हरिशब्दवद् रूपाणि कर्तव्यानि तावदेव। अतिस्त्रियै अतिस्त्रये हरये अतिस्त्रियाः मत्याः इत्यत्र यथा तद्वत् अतिस्त्रेः हरेः एवम् अतिस्त्रियाः अतिस्त्रेः अतिस्त्रीणां नदीसंज्ञा नुडागमः हरीणां अतिस्त्रियां स्त्री नदी संज्ञा अस्ति चेत् आं भवति मत्यां पक्षे अतिस्त्रौ मतौ अस्तु। इत्येवं स्त्रीशब्दस्य रूपाणि। अग्रे श्रीशब्दः तस्य प्रक्रियाम् अग्रिमे पाठे चिन्तयामः। पर्युदासः नाम तद्भिन्नः इत्यर्थः। अत्र कुत्र पदं प्रयुक्तम् इयङ् वङ् स्थानौ इत्यस्य पर्युदासः नाम यस्य इयङ् वङ् स्थान इयङ् वङ् भवितुम् अर्हति। इदानीम् अन्यद् उदाहरणं देयं चेत् अनश्वः कः अर्थः अश्वभिन्नः इत्यर्थः। अश्वभिन्नः नाम कश्चन अश्वसदृशः इत्यर्थः भवति। अयं पर्युदासः इति कथ्यते तत्सदृशः भवति अश्वभिन्नः अश्वसदृशः अनश्वः। एवं न अस्ति इति वदामि चेत् अथवा न भवति इति वदामि चेत् अथवा न पठति पठनक्रियां न करोति इत्यर्थः। अत्र पठनभिन्नः इत्यर्थः न भवति। एवञ्च अयं प्रसज्यप्रतिषेधः इति उच्यते। तत्र नयः विषये नयः अर्थद्वयम् इति चर्चा क्रियते पर्युदासः पुनः प्रसज्यप्रतिषेधः इति। यत्र समासः क्रियते तत्र पर्युदासः अर्थः भवति तद्भिन्नः तत्सदृशः इत्यर्थः। एवम् अस्त्रि इति निषेधेनापि तत्सदृशः एव गृह्यते। यत्र इयङ् वङ् भवितुम् अर्हति तस्यैव ग्रहणम्। एवञ्च कस्य इयङ् वङ् विधीयते स्त्रीशब्दस्य एव विधीयते तद्विषये एव अयं निषेधः इति। अतः ह्रस्वस्य ह्रस्वान्तस्य विषये अयं निषेधो नास्ति तदर्थं पर्युदासः इत्युक्तम्। पर्युदासः तद्भिन्नः तत्सदृशः इत्यर्थः लभ्यते। अस्तु अग्रे श्रीशब्दस्य प्रक्रियाम् अग्रिमे पाठे चिन्तयामः।
अस्तु अत्र समापयामः। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः।